अथ पञ्चचत्वारिंशः सर्गः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणः सुताः निर्ययुर्भवनात् तस्मात् सप्त सप्तार्चिवर्चसः महद्बलपरीवाराधनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदां श्रेष्ठाः परस्परजयैषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तोयदस्वननिर्घोषैर्वाजयुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टास्तडिद्वन्त इवाम्बुदाः जनन्यस्तास्ततस्तेषाम् विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्घर्षात्तप्तकाञ्चनभूषणाः अभिपेतुर्हनूमन्तम् तोरणस्थमवस्थितम् सृजन्तो बाणवृष्टिम् ते रथगर्जितनिःस्वनाः प्रावृट्काल इवाम्भोदा विचेरुर्नैरृताम्बुदाः अवकीर्णस्ततस्ताभिर्हनूमाञ्छलवृष्टिभिः अभवत्संवृताकारः शैलराडिव वृष्टिभिः सशरान् वञ्चयामास तेषामाशुचरः कपिः रथवेगांश्च वीराणाम् विचरन् विमलेऽम्बरे सतैः क्रीडम् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वा निनदम् घोरम् त्रासयंस्ताम् महाचमूम् चकार हनुमान् वेगम् तेषु रक्षस्व वीर्यवान् तलेनाभिहनत्कांश्चित्पादैः कांश्चित् परम् तपः मुष्टिभिश्चाहनत्कांश्चिन्नखैः कांश्चिद्व्यदारयत् प्रममाथोरसा कांश्चिदूरभ्यामपरानपि केचित्तस्यैव नादेन तत्रैव पतिता भुवि ततस्तेष्वपन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत् सर्वम् दिशो दशभयार्दितम् विने दुर्विस्वरम् नागा निपेतुर्भुविवाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवतारुधिरेणाथ स्रवन्त्योदर्शिताः पथि विविधैश्च स्वनैर्लङ्का ननादविकृतम् तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तदेव वीरोऽभिजगामतोरणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चचत्वारिंशः सर्गः।